भगवते वासुदेवाय। द्वितीयः स्कन्धः अथ षष्ठोऽध्यायः। ब्रह्मोवाच वाचां वह्निर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्यामृतान्नानां जिह्वा सर्वरसस्य च सर्वासूनां च वायोश्च तन्नासे परमायने अश्विनोरोषधीनां च घ्राणो मोदप्रमोदयोः रूपाणां तेजसां चक्षुर् दिवः सूर्यस्य चाक्षिणी करणौ दिशां च तीर्थानां श्रोत्रमाकाशशब्दयोः तद्गात्रं वस्तुसाराणां सौभगस्य च भाजनं त्वगस्य स्पर्शवायोश्च सर्वमेधस्य चैव हि रोमाण्युद्भिज्य जातीनां यैर्वा यज्ञस्तु संभृतः केशश्मश्रुनखान्यस्य शिलालोहाभ्रविद्युतां बाहवो लोकपालानां प्रायशः क्षेमकर्मणां विक्रमो भूर्भुवः स्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरेश्चरण आस्पदाम् अपां वीर्यस्य सर्गस्य परजन्यस्य प्रजापतेः पुंसः शिश्न उपस्थस्तु प्रजात्यानन्दनिर्वृतेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाया निरतेर्मृत्योर्निरयस्य गुदः स्मृतः पराभूतेरधर्मस्य तमसश्चापि पश्चिमः नाड्यो नदनदीनां तु गोत्राणामस्थिसङ्घतिः अव्यक्तरससिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसो हृदयं मनसः पदं धर्मस्य मम तुभ्यं च कुमाराणां भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मा परायणम् अहं भवान् भवश्चैव त इमे मुनयोग्रजाः सुरासुरनरा नागाः खगा मृगसरीसृपाः गन्धर्वाप्सरसो यक्षा रक्षो भूतगणोरगाः पशवः पितरः सिद्धा विद्याध्राश्चारणाद्रुमाः अन्ये च विविधा जीवा जलस्थलनभौकसः ग्रहर्क्षकेतवस्तारास्तरितःस्तन इतनवः सर्वं पुरुष एवेदं
भूतं भव्यं भवच्चयत् तेनेदमावृतं विश्वं वितस्तिमधितिष्ठति स्वधिष्ण्यं प्रतपन् प्राणो बहिश्च प्रतपत्यसौ एवं विराजं प्रतपस् तपत्यन्तर्बहिः पुमान् सोमृतस्याभयस्येषो मर्त्यमन्नं यदत्यगात् महिमैष ततो ब्रह्मन् पुरुषस्य दुरत्ययः पादेषु सर्वभूतानि पुंसः स्थितिपदो विदुः अमृतं क्षेममभयं त्रिमूर्धनो धायि मूर्धसु पादास्त्रयो बहिश्चासन् न प्रजानां य आश्रमाः अन्तस्त्रिलोक्यास्त्वपरो गृहमेधो बृहद्व्रतः श्रितिविचक्रमे विश्वं शासनानसने उभे यदविद्या च विद्या च पुरुषस्तु भयाश्रयः यस्मादण्डं विराट् जज्ञे भूतेन्द्रियगुणात्मकः तद्द्रव्यमत्यगाद् विश्वं गोभिः सूर्य इवातपन् यदास्य नाभ्यान्नलिना दहमासं महात्मनः नाविदं यज्ञसंभारान् पुरुषावयवादृते तेषु यज्ञस्य पशवः स वनस्पतयः कुशाः इदं च देवयजनं कालश्चोरुगुणान्वितः वस्तून्योषधयः स्नेह रसलोहमृदो जलम् ऋचो यजूंसि सामानि चातुर्होत्रं च सत्तमा नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रमः कल्पः सङ्कल्पस्तन्त्रमेव च गतयो मतयः श्रद्धा प्रायश्चित्तं समर्पणं पुरुषावयवैरेति संभाराः संभृता मया इति संभृतसंभारः पुरुषावयवैरहं तमेव पुरुषं यज्ञं तेनैवायजमीश्वरं ततस्ते भ्रातर इमे प्रजानां पतयो नव अयजन्व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काले ईजिरे ऋषयोपरे पितरो विबुधा दैत्या मनुष्याः क्रतुभिर्विभुं नारायणे भगवति तदिदं विश्वमाहितं गृहीतमायोरुगुणः सर्गादावगुणः स्वतः सृजामि तन्नियुक्तोऽहं हरो हरति तद्वशः विश्वं पुरुषरूपेण परिपाति त्रिशक्तिधृक्
इति ते विहितं तात यथेदमनुपृच्छसि नान्यद् भगवतः किञ्चित् भाव्यं सदसदात्मकम्। न भारति मे गमृशोपलक्षते न वै क्वचिन्मे मनसो मृषा गतिः न मे हृषिकाणि पतन्त्यसत्पथे यन्मे हृदौत्कण्ठ्यवताधृतो हरिः। सोऽहं समाम्नायमयस्तपोमयः प्रजापतीनामभिवन्दितः पतिः आस्थाय योगं निपुणं समाहितस्तं नाध्यगच्छम् यत आत्मसंभवः। नतोऽस्म्यहं तत् चरणं समीयुषां भवच्छिदं स्वस्त्ययनं सुमङ्गलम्। यो ह्यात्ममाया विभवं स्म पर्यगात् यथा नभः स्वान्तमथा परे कुतः। नाहं न यूयं यदृतां गतिं विदुर् न वामदेवः किमुता परे सुराः। तन्मायया मोहितबुद्धयास्त्विदम् विनिर्मितं चात्मसमं विचक्ष्महे। यस्यावतारकर्माणि गायन्ति ह्यस्मदादयः नयं विदन्ति तत्त्वेन तस्मै भगवते नमः। स एष आद्यः पुरुषः कल्पे कल्पे सृजत्यजः आत्मात्मन्यात्मनात्मानं संयच्छति च पाति च। विशुद्धं केवलं ज्ञानं प्रत्यक्षम्यगवस्थितं सत्यं पूर्णमनाद्यन्तम् निर्गुणं नित्यमद्वयं। ऋषे विदन्ति मुनयः प्रशान्तात्मेन्द्रियाशयाः यदा तदेवासत्तर्कैस्तिरोधीयेत विप्लुतम्। आद्योऽवतारः पुरुषः परस्य कालः स्वभावः सदसन्मनश्च द्रव्यं विकारो गुण इन्द्रियाणि विराट् स्वराट् स्थास्नु चरिष्णु भूम्नः। अहं भवो यज्ञ इमे प्रजेशा दक्षादयो ये भवदादयश्च स्वरलोकपालाः खगलोकपाला नृलोकपालास्तललोकपालाः गन्धर्वविद्याधरचारणेशा ये यक्षरक्षो रगनागनाथाः ये वा ऋषीणा मृषभाः पितॄणां दैत्येन्द्रसिद्धेश्वरदानवेन्द्राः
अन्ये च ये प्रेतपिशाच भूत कूष्माण्डयादो मृगपक्ष्यधीशाः यत्किञ्च लोके भगवन्महास्व दोजः सहस्वात् बलवात् क्षमावात् श्रीह्रीविभूत्यात्मवदद्भुतारणम् तत्त्वं परं रूपवदस्वरूपम् प्राधान्यतो या नृष आमनन्ति लीलावतारान् पुरुषस्य भूम्नः आपीयतां कर्णकषायशोषा ननु क्रमिष्येत इमान् सुपेशान्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कंधे षष्ठोऽध्यायः श्रीकृष्णार्पणमस्तु।